हरे ओम श्री गोविंद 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 महाविष्णुराज्ञया प्रवर्तमानस्याद्य ब्रह्मणा द्विवराधेश्वरवराह गर्भे वैवस्वतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षभरतखण्डे मेरो दक्षिणदिग्भागे श्रीशैलस्य वायुप्रदेशे कृष्णागोदावर्य मध्यदेशे श्रीनेश्वरग्रहदेवालय सन्निधौ अस्मिन् वर्तमानव्यवहारिक चान्द्रमानेन प्रभवादिषष्टिसमुद्राणां मध्ये चार्वर्णाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे शुक्लपक्षे पौर्णम्यां तिथौ मन्दवासरयुक्तायां शुभनक्षत्रे शुभयोगे शुभकरणे वङ्गुणविशेषणविशिष्टायां स्यां प्रतिदौ श्रीमान् त्रिमत गोत्रोद्भवस्यात् कुमणवडगोत्रोद्भवस्यात् कोटलक्ष्मारेड्डीनामधेयस्या कृतिका नक्षत्रजातकस्यात् तत्धर्मपत्न्यात् अनिलारेड्डीनां मेम् भरणे नक्षत्रजातकस्यात् अस्य यजमानस्य कुमारस्य अक्षितरेड्डीनामधेयस्य चित्ता नक्षत्रजातकस्यात् यजमानस्य कुमार्याः कुशीरेड्डीनां मेम् श्रवणा नक्षत्रजातकस्यात् सा कुटुम्बानां सा बान्धवानां क्षेम यजमानस्य व्यापाराभिवृद्ध्यर्थम् सा कुटुम्बानां सा गोत्रोद्भवस्य हरदशगोत्रोद्भवानि यजमानस्य नौरीवन्दनानां नेम् अस्य कुमारस्य वेङ्कटसायिप्रवन्नामधेयस्य उत्तराभाद्रनक्षत्रजातकस्य तद्धर्मपत्न्याः प्रज्ञानां नेम् पूर्वाषाढनक्षत्रजातकस्य अस्य यजमानस्य द्वितीयकुमारस्य वेङ्कटसायिपवन्नामधेयस्य पुनर्वसवनक्षत्रजातकस्य तद्धर्मपत्नी नागकव्यानां नेम् पुष्यमे नक्षत्रजातकस्य सा कुटुम्बानां सा बान्धवानां यजमानस्य शीघ्रमेव तत्सन्तानयोग्यता सिद्ध्यर्थम् उन्नत उद्योग फल उन्नत उद्योग प्राप्त्यर्थम् सा कुटुम्बानां सा गोत्रोद्भव स्यात् गौतमस्य गोत्रोद्भव यजमानस्य ज्योतिषः श्यामप्रसाद नामधेयस्य शतविषा नक्षत्रजातकस्य तद्धर्मपत्न्याः ज्योतीनां नेम् पूर्वाभाद्र नक्षत्रजातकस्य यजमानस्य कुमार्याः वर्षाणां नेम् मृगशिर नक्षत्रजातकस्य उन्नत विद्या सिद्ध्यर्थम् अस्य यजमानस्य कुमारस्य प्रणवनामधेयस्य उत्तराषाढनक्षत्रजातकस्य उन्नतविद्याप्राप्त्यर्थम् अस्य यजमानस्य उन्नत आरोग्यफल आरोग्यताफलसिद्ध्यर्थम् सा कुटुम्बानां सा गोत्रोद्भवस्य सनातनब्रह्मर्षि गोत्रोद्भवस्य गौतम्बानालनामधेयस्य धनिष्ठानक्षत्रजातकस्य तद्धर्मपत्न्याः श्रीदेवेनाम्यम् विशाखानक्षत्रजातकस्य च कुमारस्य नागवेङ्कटनितीशनामधेयस्य अनुराधानक्षत्रजातकस्य यजमानस्य व्यापाराभिवृद्ध्यर्थम् स कुटुम्बानां स गोत्रोद्भवस्य वसिष्ठगोत्रोद्भवस्य श्रीनिवासराजनामधेयस्य धर्मपत्नी देवेनाम्यमस्य कुमारस्य बालादुर्गकिरणराजनामधेयस्य यजमानस्य उन्नत आरोग्यफलसिद्ध्यर्थम् भरद्वाजगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य आश्लेषनक्षत्रजातकस्य पद्मावतीनाम्यम् शतविशानक्षत्रजातकस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य आश्लेषनक्षत्रजातकस्य धर्मपत्नी पद्मावतीनाम्यम् शतविशानक्षत्रजातकस्य अस्य यजमानस्य कुमार्याः वेङ्कटदुर्गरत्नावतीनाम्यम् धनिष्ठानक्षत्रजातकस्य शीघ्रमेव पाणिग्रहणयोग्यता सिद्ध्यर्थम् सा कुटुम्बानां सा बान्धवानां क्षेमस्थैर्यधैर्यविजयाभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम् सकलमनोवाञ्छाफलसिद्ध्यर्थम् यजमानस्यादन्मनक्षत्रवशादो नामनक्षत्रवशादो जन्मांशवशादो नामांशवशादो अष्टकवर्गगोचारलग्नवशातो शनेशग्रहस्थानेषु नीचस्थानपापतृष्टिवक्रतृष्टिसहितैर्नाकशनि अष्टमशनि सप्तमशनि पञ्चमशनि अर्थाष्टमशनि जन्मशनि दोषपरिहारार्थं शनेश्वरग्रहदेवता प्रीत्यर्थम् तिलतैलाभिषेकम् करिष्ये ॐ नीलाञ्जनसमाभासम् रविपुत्रम् जमाकृतम् छायामार्ताण्डसम्भूतम् तम् नमामि जनेश्वरम् नीलाञ्जनसमाभासम् रविपुत्रम् जमाकृतम् छायामार्ताण्डसम्भूतम् तम् नमामि जनेश्वरम् नीलाञ्जनसमाभासम् रविपुत्रम् जमाकृतम् छायामार्ताण्डसम्भूतम् तम् नमामि जनेश्वरम्
सद्यो जातं प्रपद्यामि सद्यो जाताय भवे नमो नमः भवे भवे नाथ भवे भवस्व मां भगवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमः बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ॐ घोरेभ्यो घोरेभ्य घोरघोरधरेभ्य तदुवेभ्य तद्वतदुवेभ्यो नमस्ते असुदरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमदम्नो रुद्रप्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवोम् नुगुरु ॐ शनैश्चराय नमः शान्ताय नमः सर्वाभीष्टपदायिने नमः ॐ शरण्याय नमः वरेण्याय नमः सुरलोकविहारिणे नमः सुखासनोपविष्टाय नमः ॐ सुन्दराय नमः घनाय नमः घनरूपाय नमः घनसारविलेपाय नमः ॐ घनाभरणधारिणे नमः खद्योधाय नमः मन्दाय नमः मन्दज्येष्ठाय नमः ॐ महनीयगुणात्मने नमः मध्यभावनपादाय नमः महेशाय नमः ॐ छायापुत्राय नमः श्रीशनेश्वरस्वामिने नमः वस्त्रम् पूयमानापि चन्द्राभर्तलेनो हिरण्याभ्यस्वान्नदिनो देव सोम शनेश्वरस्वामिने नमः वस्त्रम् समर्पयामि पुष्पा नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेवाय नमः शनेश्वरस्वामिने नमः पुष्पम् समर्पयामि लोहम् ॐ त्रयम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षेयमामृतात् शनेश्वरस्वामिने नमः लोहम् समर्पयामि अधनैवेद्यम् ॐ यापर्णीर्याफलापुष्पायाश्च पुष्पिणीः बृहस्पतिप्रचोदास्थानोमञ्चस्वगम् मथान् शनेश्वरस्वामिने नमः गुणोभारणैवेद्यम् समर्पयामि अधनीराजनम् ॐ तत्पुरुषाय विद्महे महादेवाय धीमदम् नो रुद्रप्रचोदयात् ईशान सर्वविद्यानामेश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् शनेश्वरस्वामिने नमः आनन्दकर्पूरनीराजनम् दर्शयामि शनेश्वरकटाश्च